ಪರಿಚಯಪುಸ್ತಕ ಅಷ್ಟಮ ಪಠ್ಯ ಸಂಗ್ರಹ್ಯ ವಿಷಯ ಇಂ ಪಠಾ ಅಸ್ಧನವ ವಿಷಯ ದತ್ತ ದತ್ತ ಪ್ರಸ್ಧ ನವಗ್ರಹ ಸೂರ್ಯ चन्द्रः मङ्गलः बुधः गुरुः शुक्रः शनिः राहुः केतुः नवनिधयः महापदं पदं शङ्खः मकरः कच्छपः मुकुन्दः कुन्दः नीलः खर्वः नवरत्नानि कविषु धन्वन्तरि धन्वन्तरिः क्षपणकः अमरसिंहः शङ्कुः वेतालभट्टः घटकर्परः कालिदास वराह मिहिरह वररुचि अग्रिम भाग परंपरा पवित्र स्नान करते हुए त्वं राजा सर्वतीर्थानां त्वमेव जगतः पिता याचितं देहि मे तीर्थ पाप अनुत आप पवित्र जल के राजा हैं आप ही इस संसार के पिता हैं हे पवित्र जल मेरे सभी पापों को हटाने के लिए मुझे मांगी हुई वस्तु दीजिए